ಮಿತ್ರಣ ನಮೋ ನಮಃ ಸಂಸ್ಕೃತ ಸಂಚಾಲ್ಮ್ ಅಭ್ಯಾಸೃಂಖೋಧೀ ಪುಸ್ತಕ ಅಭ್ಯಾಸ ವಯಂ ಕೂಡ ಆಸ್ಮ ಇ ಅಭ್ಯಾಸ ಕೂತ್ರ ಅವಧೇಯಕಸ್ತಿ ಎತ್ ಪ್ಯಂತಮ್ಮ

जानीमः चिनोमि चिनुमः ददामि दद्मः रोदिमि रुदिमः शक्नोमि शक्नुमः स्वीकरोमि स्वीकुर्मः प्राप्नोमि प्राप्नुमः क्रीणामि क्रीणीमः शृणोमि शृणुमः शृण्मः रूपद्वयमपि भवति अग्रिमम् अभ्यासं कुर्मः अधोनिर्दिष्टानां प्रश्नानाम् उत्तरं लिखन्तु उदाहरणं किं भवन्तः कार्यं कुर्वन्ति आम् वयं कार्यं कुर्मः हा अग्रे किी गाया आम वह गीत गायाम कि लाभ प्राप्व न वाभ कि उत्तरम् जानन्ति न वयम् उत्तर न जानीमः कि किं भवन्तः फलं क्रीणन्ति आम् वयं फलं क्रीणीमः किं भवन्तः पुस्तकं स्वीकुर्वन्ति आम् वयं पुस्तकं स्वीकुर्मः अग्रिमः अभ्यासः आवरणे विद्यमानयोः क्रियापदयोः मध्ये उचितं रूपम् उपयुज्य पूर्णं वाक्यं वदन्तु आवरणे यद्यपि रूपद्वयं दत्तमस्ति तत्र एकमेव शुद्धं यथा ग्राहकाः तण्डुलं क्रीणान्ति क्रीणन्ति ग्राहकाः तण्डुलं न्ति वयं संस्कृताध्ययनं करोमः कुर्मः वयं संस्कृताध्ययनं कुर्मः के अपि प्रयत्नेन विना फलं न प्राप्नोति प्राप्नुवन्ति के अपि प्रयत्नेन विना प्राप्नुवन्ति वयम् आकाशवाणीवार्तां शृणुमः शृणुमः वयं क्रीडितुं कन्दुकं गृह्णामः गृह्णीमः वयं क्रीडितुं कन्दुकं गृह्णीमः चोराः अन्यान् वञ्चयितुं शक्नुवन्ति शक्नु चोराः अन्यान् वञ्चयितुं शक्नुवन्ति वयं निर्धनेभ्यः वस्त्राणि दद्मः ददामः वयं निर्धनेभ्यः वस्त्राणि दद्मः ताः क्रीडावार्तां न शृण्वन्ति श्रुण्वन्ति ताः क्रीडावार्तां न शृण्वन्ति पतामः चेदपि वयं न रोदिमः रुदिमः

अग्रिमः अभ्यासः उदाहरणे यथा दर्शितं तथा त्रीणि वाक्यानि लिखन्तु उदाहरणम् एवमस्ति यथा सः विद्यालयं गच्छति ते विद्यालयं गच्छन्ति अहं विद्यालयं गच्छामि वयं विद्यालयं गच्छामः अग्रे सः पाठं पठति ते पाठं पठन्ति अहं पाठं पठामि वयं पाठं पठामः सः विषयं चिन्तयति ते विषयं चिन्तयन्ति अहं विषयं चिन्तयामि वयं विषयं चिन्तयामः सः चित्रं लिखति ते चित्रं लिखन्ति अहं चित्रं लिखामि वयं चित्रं लिखामः सः

सर्वं स्मरामः सा योगासनं करोति ताः योगासनं कुर्वन्ति अहं योगासनं करोमि वयं योगासनं कुर्मः सा पुत्रीं पालयति ताः पुत्रीं पालयन्ति अहं पुत्रीं पालयामि वयं पुत्रीं पालयामः सा शुनकं ताडयति ताः शुनकं ताडयन्ति अहं शुनकं ताडयामि वयं शुनकं सा गृहे तिष्ठति ताः गृहे तिष्ठन्ति वयं गृहे तिष्ठामः सा सम्यक् पचति ताः सम्यक् पचन्ति अहं सम्यक पचामि वयम सम्यक पचामः अग्रिमः अभ्यासः आवरणे दत्तस्य धातोः उचित रूपेण वाक्यं लिखन्तु यथा ते देहलीं गम् ते देहलीं गच्छन्ति अग्रे अहं गीतं श्रु अहं गीतं शृणोमि सः आगम् चेत् अहमपि आगम् सः आगच्छति चेत् अहमपि आगच्छामि वैद्याः औषधं दा वैद्याः औषधं ददति ताः नूतनशाटिकाः इच्छ ताः नूतनशाटिकाः इच्छन्ति वयं पर्वतम गन्तुं शक वयम् पर्वतं गन्तुं शक्नुमः धनिकाः आभरणानि क्री धनिकाः आभरणानि क्रीणन्ति अहमपि मधुरम् इच्छ अहमपि मधुरम् इच्छामि अर्चकाः पुष्पाणि चिन् अर्चकाः पुष्पाणि चिन्वन्ति ते बालाः किमर्थं रुद् ते बालाः किमर्थं रुदन्ति वयं प्रातः शीघ्रम् उत्तिष्ठ वयं प्रातः शीघ्रम् उत्तिष्ठामः धावश्वाः शीघ्रं धाव। धावन्ति भवन्तः किं पठ भवन्तः किं पठन्ति तं विषयं वयं न जानं विषयं वयं न जानीमः महाराजः वार्तां प्रेष महाराजः वार्तां प्रेषयति वयम् अग्रिमे पाठे मेलिष्यामः नमो नमः